नमः। सप्तमी कक्षायां विद्यमानः सप्तमः पाठः संकल्पः सिद्धिदायकः इति पाठविवरणं प्रचलति। पाठवाचनं कृतं पूर्वम् अस्माभिः। तत्र विवरणेऽपि केचन भागाः दृष्टाः, केचन भागान् पश्यामः। तत्र पार्वती किं करोति स्म? पार्वती तपः तपति स्म। अत्र स्म इति तपति इति क्रियापदेन सह दृश्यते। स्म इति प्रयोगः भूतकालं द्योतयति। जब किसी वाक्य में स्म इस शब्द का प्रयोग हो तो यह समझ जाना चाहिए कि यह वाक्य हमें भूतकाल का अर्थ बता रहा है। पार्वती कथं तपः तपति स्म? पार्वती मनसा वचसा कर्मणा च तपः तपति स्म। अत्र मनसा इति शब्दः तृतीया विभक्तिः एकवचने वर्तते। मनस् इति नपुंसकलिङ्गः शब्दः। तत्र मनसा इत्यस्य अर्थः मनसे, मन के द्वारा इति। रूपाणि एवं भवन्ति: मनः मनसि, मनांसि, मनः मनसि, मनांसि, मनसा इति। वचसा, वचन के द्वारा। वचस् इति नपुंसकलिङ्गशब्दस्य तृतीया विभक्तिः एकवचनं। रूपं पूर्ववत्: वचः वचसि वचांसि, वचः वचसि वचांसि, वचः न, वचसा वचोभ्यां वचोभिः इति। कर्मणा, कर्मन् इति नपुंसकलिङ्गशब्दः तृतीया विभक्तिः एकवचनं। कर्म कर्मणि कर्माणि, कर्म कर्मणि कर्माणि, कर्मणा इति तृतीया विभक्त्याः एकवचनरूपम्। कदाचित् रात्रौ स्थण्डिले, कदाचिच्च शिलायां स्वपिति स्म। का? पार्वती रात्रौ कुत्र स्वपिति स्म? पार्वती कदाचित् स्थण्डिले, कदाचित् शिलायां स्वपिति स्म। अत्रापि स्म इति पदप्रयोगः दृश्यते। स्थण्डिले अर्थात् भूमौ इत्यर्थः। कदाचिच्च, कदाचित् च कदाचिच्च इति सन्धिः जाता। कभी, यदा कदा। शिलायां, प्रस्तरखंडे अर्थात पत्थर, पहाड़ के ऊपर। स्वपिति, शयनं करोति। स्वपिति, स्वप् इति धातुः। प्रथमपुरुषः एकवचनरूपं स्वपिति, द्विवचनं स्वपितः, बहुवचनं स्वपन्ति। पार्वती मनसा वचसा कर्मणा सर्वान् विचारान् परित्यज्य तपस्याम् एव करोति स्म। सर्वाणि कार्याणि शिवस्य कृते एव करोति स्म। रात्रिकाले कदाचित् भूमौ शयनं करोति स्म, कदाचिच्च प्रस्तरखण्डे शयनं करोति स्म। अर्थात् सा सर्वं सुखं त्यक्तवती एव सा कठिनं तपः आचरति स्म। एवं सा कठिनं तपः आचरति स्म। एकदा विजया अवदत्, पार्वती विजया च गौरीशिखरं गतवती। तत्र पार्वती शिवस्य कृते तपस्यां करोति स्म। एवं बहूनि दिनानि तत्रैव व्यतीतानि आसन्। एकस्मिन् दिने विजया पार्वतीम् अवदत्। नाटक में संभाषण है, मतलब बातचीत है, और विजया पार्वती की प्रिय सखी है। तो और प्रिय सखी क्यों है? तो वो उसके साथ गई कहाँ? पर्वत पर। इसी से पता चलता है कि वो उसकी प्रिय सखी थी। तो उस विजया ने पार्वती जी से कहा, पार्वती विजया अवदत्, सखी तपः प्रभावात् हिंस्र पशवोपि तव सखायः जाताः। सखी इति स्त्रीलिङ्गशब्दः संबोधनरूपं हे सखी इति।
पूर्णरूपाणि हे सखि, हे सख्यौ, हे सख्यः इति। के पार्वत्यः सखयः जाताः? हिंस्रपशवः पार्वत्याः सखायः जाताः। हिंस्रपशवः, हिंसकाः पशवः, हिंस्रपशवः। शेर, चीता, भालू इत्यादि। कस्मात् प्रभावात् हिंस्रपशवः सखायः जाताः? पार्वत्याः तपः प्रभावात् हिंस्रपशवः सखायः जाताः। सखी, सखी इति पुल्लिङ्गशब्दस्य प्रथमाविभक्त्याः बहुवचनरूपं सखायः इति। पूर्वं च अस्माभिः हे सखी इति रूपं दृष्टं। तत्र ईकारान्तः स्त्रीलिङ्गशब्दः, अत्र इकारान्तः पुल्लिङ्गशब्दः सखा, सखायौ, सखायः इति। पार्वती कठोरं तपः आचरितवती। तपसा प्रभावेन हिंस्राः, व्याघ्राः इत्यादयः, सिंहाः, व्याघ्राः इत्यादयः क्रूरपशवः अपि पार्वत्याः सखायाः जाताः। पञ्चाग्निव्रतमपि त्वम् अतपः, पुनरपि तव अभिलाषः न पूर्णः अभवत्। पञ्चाग्निव्रतमपि, पञ्च अग्नि व्रतम् अपि। अत्र पञ्च अग्नि इति अत्र सवर्णदीर्घसन्धिः जाता। पञ्चाग्नि इति पञ्चाग्नि व्रतम् इति उभयत्र समासः जातः। ततोऽग्रे सम्पूर्णं पदं मेलयित्वा लिखितं पञ्चाग्निव्रतमपि। पञ्च अग्निमध्ये कृतं व्रतं पञ्चाग्निव्रतं। तद् एवं भवति। चतुर्दिक्षु चत्वारो अग्नयः प्रज्वलिताः भवन्ति। उपरि सूर्यः तपते, तेषां मध्ये उपविश्य तपः क्रियते। जो व्यक्ति तप करने पंचाग्नि व्रत करता है, उसके चारों ओर अग्नियाँ प्रज्वलित होती हैं और ऊपर से सूर्य तपता है। तो एवं 5 अग्नियों के मध्य में बैठकर जो तप किया जाता है वह पंचाग्नि व्रत कहलाता है। तप इति धातोः लङ् लकारः अतपत्, अतपताम्, अतपन्, अतपः, अतपतम्, अतपत, अतपम्, अतपाव, अतपाम इति। पुनरपि अर्थात तथापि, अभिलाषः इच्छा। तत्र विजया पार्वतीं कथयति, हे सखी, तव तपः प्रभावेन दुष्टाः वन्यजन्तवः अपि मित्रवत् व्यवहरन्ति। त्वं पञ्चाग्निव्रततपः अपि कृतवती, किन्तु त्वं शिवं न प्राप्तवती। किमर्थं तव तपः सफलं नास्ति इति। अर्थात् सा प्रियसखी खलु, तस्याः चिन्ता, मम सखी एतावत् प्रयत्नं करोति, अथापि शिवः एतस्याः प्रार्थनां न शृणोति खलु इति। अतः पार्वती तस्याः व्याकुलतां चिन्तां ज्ञात्वा वदति, अयि विजये, किं न जानासि, मनस्वी कदापि धैर्यं न परित्यजति, अपि च मनोरथानाम् अगतिः नास्ति। विजया इति स्त्रीलिङ्गशब्दः, तस्य सम्बोधनरूपं हे विजये, हे विजये, हे विजयाः इति। ऐ इति सम्बोधनवाचकम् अव्ययपदम्। ऐ हे इत्यर्थः। हे विजये, किं त्वं न जानासि, यः मनस्वी भवति सः कदापि धैर्यं न त्यजति। मनस्वी अर्थात् धीरः इत्यर्थः। मनस्वी संकल्पशक्तिमान् जनः, दृढनिश्चयवान्। पार्वती
अन्ते कथायाः अन्ते शिवं प्राप्नोति तर्हि तस्याः अन्तः किमासीत् दृढनिश्चयः। अतः अस्माभिः अपि यदि किमपि प्राप्तव्यं तर्हि तत्र दृढनिश्चयः नितान्तम् अपेक्षितः। अहमपि मनस्विनी अस्मि, धैर्यं न त्यजामि इति पार्वती वदति। मनोरथः नाम इच्छा, अगतिः, अपूर्तिः, असफलता। अहं तपः न त्यक्ष्यामि। येषाम् इच्छा दृढा वर्तते तेषाम् असफलता नास्ति, तेषां फलस्य प्राप्तिः भवत्येव। मनस्वी किन्न परित्यजति, मनस्वी कदापि धैर्यं न परित्यजति। मनस्वी किमर्थं धैर्यं न त्यजति? सः लक्ष्यं पश्यति, कष्टं न पश्यति, अतः मनस्वी धैर्यं न परित्यजति। केषाम् अगतिः नास्ति? मनोरथानाम् अगतिः नास्ति। मनोरथानां पूर्वमुक्तम् इच्छावताम् इत्यर्थः, अगतिः अपूर्तिः असफलता इत्यर्थः। मनोरथानाम् अगतिः नास्ति, मनोरथाः अवश्यं सफलाः भवन्ति। अस्माभिः प्रतीक्षा करणीया, निराशा न प्राप्तव्या। अतः एवं पार्वत्याः वचनं श्रुत्वा विजया वदति, त्वं वेदम् अधीतवती, यज्ञं सम्पादितवती, तपः कारणात् जगति तव प्रसिद्धिः इति। अधीतवती, अध्ययनं कृतवती इत्यर्थः। सम्पादितवती, सम्पादनं कृतवती इत्यर्थः। भवती तु वेदानाम् अध्ययनं कृतवती, यज्ञान् अपि कृतवती, भवती कठोरतपस्याम् अपि कृतवती। तेन सम्पूर्णसंसारे भवत्याः प्रसिद्धिः अस्ति। भवती महत् तपः आचरति इति ख्यातिः अस्ति। ख्यातिर्नाम प्रसिद्धिः इत्यर्थः। पार्वती किम् अधीतवती? पार्वती वेदम् अधीतवती। पार्वती किं सम्पादितवती? पार्वती यज्ञं सम्पादितवती। जगति कस्याः प्रसिद्धिः अभवत्? जगति पार्वत्याः प्रसिद्धिः अभवत्। कस्मात् कारणात् पार्वत्याः प्रसिद्धिः अस्ति? तपः कारणात् जगति पार्वत्याः प्रसिद्धिः अस्ति। अग्रे वदति विजया, अपर्णा इति नाम्ना अपि त्वं प्रथिता, पुनरपि तपसः फलं नैव दृश्यते। प्रथिता अर्थात् प्रसिद्धा वर्तते इत्यर्थः। केन नाम्ना प्रसिद्धा? अपर्णा इति। तथापि किं न दृश्यते? तपसः फलं न दृश्यते। तपसः इत्यस्य अर्थः तपस्यायाः इति। तपस् इति नपुंसकलिङ्गशब्दस्य षष्ठी विभक्तिः एकवचनरूपं तपसः इति। फलं, परिणामः इत्यर्थः। तत्र पार्वती किमर्थम् अपर्णा इति नाम्ना प्रथिता इति चेदुच्यते, पार्वती सहस्रवर्षं यावत् तपसि आहारे फलम् एव खादितवती। अनन्तरं सा वृक्षात् पतितानि बिल्वपत्राणि खादितवती, परन्तु अग्रे सा तानि पत्राणि अपि त्यक्तवती। तदा सा अपर्णा इति नाम्ना प्रसिद्धा। अर्थात जिसने अंत में अर्थात व्रत के अंतिम समय में पर्ण को खाना भी छोड़ दिया हो, वो अपर्णा कहलाता है। ऐसे व्रत का आचरण किसने किया? पार्वती ने किया। विजया वदति, भवती कठिनं तपः अपि आचरितवती, परन्तु यस्मै फलाय पार्वती तपः करोति तत्फलम् अस्ति शिवस्य पतिरूपेण प्राप्तिः। तत्फलं तु न प्राप्तमेव, शिवः न आगतः एव। तस्मात् पार्वत्याः सखी विजया व्याकुला अभवत्। अद्य अलम्, अग्रिमं श्वः पश्यामः। धन्यवादाः।